वेल्कम टू EPG पाठशाला भवद्भ्यः सर्वेभ्यः स्वागतम्। अहं विष्णुनम्बूतिरिः। अत्र पञ्चमं पत्रं प्रचलति। लघुशब्देन्दुशेखरे अच्छसन्धिप्रकरणम्। अद्य स्थानिवद्भावसम्बन्धिनि अचः परस्मिन् इति सूत्रे पाठो भवति। अस्मिन् पाठ्यांशे मुख्याः अंशाः अचः परस्मिन् इत्यत्र पूर्वविधिशब्दे भावसाधनत्वं वा कर्मसाधनत्वं वा तथा पूर्वशब्देन व्यवहितपूर्वत्वं वा अव्यवहितपूर्वत्वं वा ग्राह्यम्। नपदान्तसूत्रं तदुदाहरणानि, नपदान्तसूत्रे द्युर्वचनसवर्णादिग्रहणस्य प्रयोजनम् इत्येते विषयाः विचार्यन्ते। अचः परस्मिन् पूर्वविधौ इति सूत्रे अचः परस्मिन् पूर्वविधौ इत्येतेषां पदानां सार्थक्यं, भावाभावयोरुभयोरप्यतिदेशः इत्यादिकं पूर्वपाठे विचारितं। पूर्वविधिशब्देन पूर्वपरसम्बन्धी विधिः न गृह्यते, किन्तु पूर्वस्यैव सम्बन्धी विधिः ग्राह्यः इति च तत्र पठितम्। इदानीम् एकेन विधिशब्देन कर्मसाधनविधिशब्दः भावसाधनविधिशब्दश्च तन्त्रेण निर्दिष्टः इत्यादि प्रदर्श्यते। पूर्वविधिशब्दे पूर्वशब्दश्रवणे आकाङ्क्षा जायते, कस्मात् पूर्वस्य विधाविति। तत्र यदि अच्पदं पञ्चम्यन्ततया पूर्वस्य इत्यत्रापि सम्बध्यते, षष्ठ्यन्ततया आदेशः इत्यत्रापि, तर्हि परनिमित्तकः अचः आदेशः स्थानिवत् स्यात्। स्थानिभूताद् अचः पूर्वस्य विधौ कर्तव्ये इत्येवं सूत्रार्थः सम्पद्यते। तदा आयन् आसन् धिन्वन्ति कृण्वन्ति इत्यादौ स्वविधौ स्थानिवद्भावः न सिद्ध्येत् इति दोषे उक्ते अयं विधिशब्दः अस्त्येव कर्मसाधनः विधीयते विधिरिति, अस्ति च भावसाधनः विधानं विधिरिति। तत्र कर्मसाधनस्य विधिशब्दस्य उपादाने न सर्वमिष्टं सङ्गृहीतमिति कृत्वा भावसाधनस्य विधिशब्दस्य उपादानं विज्ञास्यते पूर्वस्य विधानं प्रति, पूर्वस्य भावं प्रति पूर्वः स्यादिति इति समाहितं भाष्ये। तत्र कैयटेन उक्तं भावसाधनः एव विधिशब्दः व्यापकत्वादाश्रय्यते, पूर्वस्येति च षष्ठी सम्बन्धसामान्ये विज्ञायते इति। अत्र भावसाधनः एव इत्येवकारेण कर्मसाधनस्य विधिशब्दस्य ग्रहणं नास्ति इति प्रतीयते, परन्तु कर्मसाधनः अपि ग्राह्यः इति नागेशमतं। तथा हि शेखरे उच्यते, वस्तुतः अत्र पूर्वविधिशब्दे तन्त्रम् एकस्य उक्तः अर्थः, द्वितीये भावे किः सम्बन्धसामान्यषष्ठ्यन्तपूर्वशब्देन समासः, विधिः भावः पूर्वसम्बन्धि भावे तत्स्थितौ स्थानिवत् इत्यर्थः इत्येव। सूत्रकृत पूर्वविधिशब्दः तन्त्रेण उच्चारितः। एकेन उच्चारणेन बहुअर्थपरतासम्पादने इच्छा भवति तन्त्रं। प्रकृते पूर्वस्य विधिः पूर्वविधिः इत्येव विग्रहः, परन्तु यदा विधिशब्दे किप्रत्ययः भावार्थकः तदा तदनुरोधेन पूर्वस्येति कर्तरिषष्ठी पूर्वकर्तृकः विधिः इत्यर्थः। विधिशब्दस्य भवनम् इत्यर्थः, धात्वर्थस्य अविवक्षितत्वात्। तथा च पूर्वकर्तृकं भवनम् इत्यर्थः। यदा विधिशब्दे किप्रत्ययः कर्मार्थकः तदा तदनुरोधेन पूर्वस्येति शेषषष्ठी पूर्वसम्बन्धी विधिरित्यर्थः। विधिशब्दस्य च विधेयम् इत्यर्थः। तथा च पूर्वोद्देश्यकं कार्यम् इत्यर्थः। अथवा पूर्वस्येति उभयत्र भावसाधनत्वे वा कर्मसाधनत्वे वा सम्बन्धसामान्ये शेषषष्ठ्यन्तमेव अस्तु। तथा च पूर्वसम्बन्धिकार्यं पूर्वसम्बन्धिविधानम् इत्यर्थः। पूर्वसम्बन्धिविधानम् इत्यत्र कर्तृक्रियाभावः सम्बन्धः। पूर्वस्य सतः कार्यान्तरविधाने इति कर्मसाधनत्वे आशयः।
पूर्वत्वेन असतः पूर्वत्वेन विधानं भावनम् इति भावसाधनत्वे आशयः। यथा आयन् इत्यत्र परनिमित्तकः इणोयणिति इकारस्य यकारादेशः स्थानिवत् इकारवत् स्यात् स्थानिभूतादचः पूर्वत्वेन अविद्यमानस्य पूर्वत्वेन आडागमस्य विधानं प्रति। तथा च आडागमः सिद्ध्यति। पठयति इत्यत्र पट् णिच् अति इति स्थिते परनिमित्तकः उकारलोपः पूर्वस्य पट् इत्यस्य वृद्धिविधिं प्रति स्थानिवत् भवति। इदानीं शेखरे वाक्यमस्ति अत एव ऐनेय इत्यादौ यस्येति च इति लोपे तस्य स्थानिवत्वात् सन्नियोगशिष्टन्यायप्राप्त निवृत्तिप्रतिबन्धेन नकारस्थितिः इति। अनेन भावसाधनविधिशब्दे प्रमाणं फलं च दर्शयति नागेशः। वर्णवाची एतशब्दः ततः स्त्रियां वर्णादनुदात्तात् तोपधात् तो नः इति सूत्रेण ङीप् तत्संयोगेन तकारस्य नकारादेशश्च विहितः एनी इति सिद्ध्यति। एन्याः अपत्यम् इत्यर्थे स्त्रीभ्यो ढक् इति सूत्रेण एनी शब्दात् ढकि तस्य आयनेयीनीयः फ ढ ख च छ ख घां प्रत्ययादीनाम् इति सूत्रेण एयादेशे एनी एय इति स्थिते आदिवृद्धौ यस्येति च इति ईकारलोपे ऐन् एय इति जायते। अत्र सन्नियोगशिष्टानाम् एकतरापाये अन्यतरस्याप्यपायः इति परिभाषया ङीपः ईकारस्य लोपेन निवृत्तौ तत्सन्नियोगशिष्टस्य नकारस्यापि तकारत्वापत्तिः। पूर्वविधिशब्दे विधिशब्दस्य भावसाधनत्वस्वीकारात् परनिमित्तकः ईकारस्य लोपः स्थानिवत् स्यात् स्थानीभूतादचः पूर्वत्वेन नकारस्य भावं प्रति इत्येवम् अर्थे सति ऐनेयः इति सिद्ध्यति। अनन्तरं शेखरे वाक्यमस्ति अत एव नपदान्तसूत्रे पञ्चेन्द्राण्यो देवता अस्य पञ्चेन्द्रः इति लुकिनस्थानिवद् इत्यस्य उदाहरणं दत्तं भाष्ये। अन्यथा तत्र पूर्वत्वेन दृष्टस्य सम्बन्धिनः कस्यचित् विधेयस्य अभावात् स्थानिवत्व अप्राप्तिरेव इति तदसङ्गतिः स्पष्टैव इति। अचः परस्मिन् पूर्वविधावित्यनेन विहितः स्थानिवद्भावः नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरुविधिषु इत्यनेन निषिध्यते। तत्र वार्तिकं विद्यते क्वि लुक् उपधात्वचङ्परनिर्ह्रासकुत्वेषु उपसङ्ख्यानम् इति। क्वि लुगादिविधावपि स्थानिवद्भावप्रतिषेधो वक्तव्यः इति तदर्थः। लुकि कर्तव्ये परनिमित्तकस्य अजादेशस्य स्थानिवद्भावे सति दोषस्य पञ्चेन्द्रः दशेन्द्रः इत्युदाहरणं दत्तं भाष्ये। तथा हि पञ्च इन्द्राण्यः देवताः अस्य इत्यर्थे सास्य देवता इति तद्धितार्थे विषये पञ्चन् शब्दस्य तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण द्विगुः। ततः तद्धिते अणि पञ्चन् जस् इन्द्राणी जस् अण् इति स्थिते सुपोधातुप्रातिपदिकयोः इति सूत्रेण सुब्लुकि द्विगोर्लुगनपत्ये इति सूत्रेण अणः लुकि नलोपः प्रातिपदिकान्तस्य इति नलोपे आद्गुणः इति गुणे च पञ्चेन्द्राणी इति लभ्यते। लुक् तद्धितलुकि इति ङीषः लुकि ङीषसंयोगेन विहितस्य आनुगागमस्य निवृत्तिः इष्यते। तथा हि इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुराचार्याणाम् आनुक् इति सूत्रेण ङीष् आनुक् च विधीयते। सन्नियोगशिष्टानाम् एकतरापाये अन्यतरस्याप्यपायः इति न्यायेन ङीषानुकौ सहैव भवतः। ङीषः अभावे आनुगपि न भवति। परन्तु परनिमित्तकस्य ङीष्लुकः पूर्वविधिं प्रति आनुकः पूर्वत्वेन भावं प्रति स्थानिवद्भावे सति आनुकः निवृत्तिः न भवेत्। श्रवणं प्रसज्येत इत्यर्थः।
लुकीकृते न स्थानिवत् इति वचनात् तु दोषो नास्ति। विधिशब्दस्य भावसाधनत्व अभावे हि पूर्वोद्देश्यकस्य कस्यापि कार्यस्य पञ्चेन्द्र इत्यत्र अभावात् स्थानिवद्भाव अभावात् निषेधोऽपि व्यर्थः स्यात्। परन्तु कृतस्तु निषेधः भावसाधनत्वे प्रमाणम्। अनन्तरं शेखरे विद्यते प्रकृतसूत्रेऽपि भाष्ये कर्मसाधनस्य विधिशब्दस्योपादाने न सर्वमिष्टं सङ्गृहीतमिति भावसाधनः विज्ञास्यते पूर्वस्य विधानं प्रति पूर्वस्य भावं प्रति स्थानिवत् इत्युक्तं। तत्र भावसाधनः इत्यस्य सोऽपि इत्यर्थः इति। पूर्वविधिशब्दे तन्त्रमाश्रित्य कर्मसाधनभावसाधनयोः स्वीकारे भाष्यविरोधः। तथा हि कर्मसाधने सर्वेष्ठसिद्ध्यभावात् यथा सर्वेष्ठसिद्धिः स्यात् तथा भावसाधनः आश्रीयते इत्याशयः प्रतीयते। कैयडोऽपि भावसाधनः एव व्यापकत्वाद् आश्रीयते इत्यवोचत्। एवं प्राप्ते नागेशः आह तन्त्रेण कर्मसाधनविधिशब्दस्यापि ग्रहणे भाष्यविरोधो वा कैयटविरोधो वा नास्ति। कथं? भावसाधनः विज्ञास्यते इति भाष्यस्य भावसाधनः अपि विज्ञास्यते इत्यर्थः। कैयडेऽपि एव इत्यव्ययस्य अवधारणमर्थः न, किन्तु अप्यर्थे एव शब्दः। कथम्? अव्ययानाम् अनेकार्थत्वात्। तथा च भावसाधनः एव विज्ञास्यते इत्युक्ते भावसाधनः अपि विज्ञास्यते इत्यर्थः। उभयोरपि तन्त्रेण सूत्रे ग्रहणम् इत्येव अतः युक्तम् इति नागेशस्य सिद्धान्तः। शेखरे वाक्यं विद्यते पूर्वत्वञ्च व्यवहिताव्यवहितसाधारणम् अव्यवहितग्रहणे मानाभावात् स्वरे निषेधाच्च तेन पठयतीति सिद्धम् इति। छन्दसि परेऽपि इत्युक्त्वा व्यवहिताश्च इति विशिष्य सूत्रितत्वात् पूर्वपरादिशब्दानाम् अव्यवहिते मुख्यतया वृत्तिः इति ज्ञातम्। तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यत्र निरन्तरोच्चारणार्थकनिर्दिष्टग्रहणाच्च व्यवहितेऽपि तेषां वृत्तिरस्ति इत्यवधारितम्। मथुरायाः पूर्वं पाडलिपुत्रम् इत्यादौ लौकिकप्रयोगेऽपि व्यवहितेऽपि पूर्वशब्दः दृष्टः। अमीषां ब्राह्मणानाम् अन्त्यात् पूर्वमानय इत्युक्ते अव्यवहितपूर्व एव लोकेऽपि आनीयते इति अव्यवहितस्थले पूर्वशब्दप्रयोगः लोकेऽपि दृष्टः। एवञ्च व्यवहित अव्यवहितसाधारणतया शास्त्रे लोकेऽपि पूर्वादिशब्दप्रयोगदर्शनात् इह अचपरस्मिन् पूर्वविधौ इत्यत्र पूर्वशब्देन व्यवहितस्यापि ग्रहणमस्ति वा उत अव्यवहितस्यैव ग्रहणम् इति संशयः। भाष्ये च किं किं पुनः अनन्तरस्य विधिं प्रति स्थानिवद्भावः आहोस्वित् पूर्वमात्रस्य इत्याशङ्क्य उभयोः पक्षयोः विशेषो विचारितः। व्यवहित अव्यवहितसाधारणतया पूर्वमात्रे पूर्वशब्दस्य सर्वत्र वृत्तिः। यत्र अव्यवहितपूर्वस्य ग्रहणम् इष्यते तत्र यत्नः क्रियते। यथा तस्मिन्निति निर्दिष्टे इत्यत्र निर्दिष्टग्रहणात् अव्यवहितस्यैव पूर्वस्य ग्रहणमिति ज्ञायते। छन्दसि परेऽपि इत्यत्र उत्तरांशविकलायाः तस्मादिति परिभाषायाः उपस्थानात् अव्यवहितपूर्वार्थवृत्तितया व्यवहिताश्चेति पृथगुक्तम्। प्रकृते पूर्वविधावित्यत्र अव्यवहितपूर्वार्थकग्रहणे विशिष्यप्रमाणं नास्ति। किञ्च यदि अव्यवहितस्यैव ग्रहणं स्यात् तर्हि नपदान्तद्विर्वचन सूत्रे नपदान्तद्विर्वचनवरे यलोपस्वर इत्यत्र स्वरविधौ कर्तव्ये स्थानिवत् न इत्यंशः व्यर्थः स्यात्। तथा हि कृधातोः सनि सनियङोः इति द्वित्वे कृ कृ स इति स्थिते उरत् इति सूत्रेण अभ्यास ऋकारस्य अकारादेशे रपरत्वे हलादिशेषे कुहोश्चुः इति सूत्रेण चुत्वे
सन्यतः इति इत्वे चि कृ स इत्यत्र अध्यनगमांसनि इति ऋकारस्य दीर्घे ऋत इद्धातोः इति इत्वे रपरत्वे चिकिरि स इति स्थिते हलिच इति सूत्रेण दीर्घे आदेशप्रत्ययोः इति षत्वे च चिकीर्ष इति धातुः सम्पद्यते। अस्मात् णुल् तृचौ इति सूत्रेण णुलि युवोरनागौ इति अकादेशे अतो लोपः इत्यल्लोपे च चिकीर्ष अक। इदानीं लिति इति सूत्रेण णुलं निमित्तीकृत्य पूर्वस्य उदात्तः कर्तव्यः। तदा परनिमित्तकस्य अल्लोपस्य स्थानिवद्भावे सति ईकारस्य उदात्तस्वरः न सिद्ध्येत् इति नपदान्तसूत्रेण स्थानिवद्भावनिषेधः आरब्धः। यदि अव्यवहितपूर्वस्यैव विधौ स्थानिवद्भावः तर्हि ईकारस्य लोपस्थान्यकारात् पूर्वत्वाभावेन स्थानिवत्वाभावात् निषेधो व्यर्थः स्यात्। अतः कृतस्तु निषेधः लिङ्गं भवति व्यवहितपूर्वस्यापि ग्रहणं प्रति। पठयति इति व्यवहितपूर्वस्थले स्थानिवद्भावस्य फलम्। अनन्तरं शेखरे वर्तते प्रकृते च द्वित्वनिषेधे स्थानिवत्वप्राप्तिः इति। तत्र प्रकृते इत्युक्ते कौमुद्याम् इकोयणित्रे सूत्रस्य सुध्युपास्यः इत्युदाहरणम् उपन्यस्य तत्र सुधुय् उपास्य इति स्थिते स्थानिवदादेशः इति यकारस्य स्थानिवद्भावेन अच्युत्वे अनचि च इति द्वित्वनिषेधः प्राप्नोति। परन्तु अनल्विधौ इति स्थानिवद्भावनिषेधात् द्वित्वं प्रवर्तत एव। एवं स्थिते अचपरस्मिन् पूर्वविधौ इत्यनेन पुनः स्थानिवद्भावः परनिमित्तकः यणादेशः स्थानिवद्भवति पूर्वस्य धकारस्य द्वित्वनिषेधे कर्तव्ये इति। एवं सुध्युपास्यः इत्यत्र धकारस्य अनिचि च इत्यनेन द्वित्वनिषेधः प्रकृतः। तदेव इदानीम् उच्यते शेखरे प्रकृते द्वित्वनिषेधे इत्युक्ते अचिपरे द्वित्वं न स्यादिति प्रसज्यप्रतिषेधाश्रयणेन सूत्रार्थः अनचि च इत्यत्र उच्यते। तथा च अनचि च इत्यनेन द्वित्वनिषेधे प्राप्ते इति। एवम् अचपरस्मिन् पूर्वविधौ इति सूत्रस्य विषये शेखरे व्याख्यानं तत्र अस्माभिः दृष्टम्। इदानीं नपदान्तद्युर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति सूत्रं कौमुद्याम् उपन्यस्तं। तत्र शेखरः नपदान्तसूत्रस्य कोऽर्थः तत्र पदान्तद्युर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति समस्तं पदं पदान्तश्च दुर्वचनञ्च वरे च यलोपश्च स्वरश्च सवर्णश्च अनुस्वारश्च दीर्घश्च जशि च चरि च इति द्वन्द्वः। वरे इत्यत्र सप्तम्याः अलुक् सौत्रः विधिशब्दस्य प्रत्येकं सम्बन्धः। तथा च पदान्तविधौ द्विर्वचनविधौ वरेविधौ यलोपविधौ स्वरविधौ सवर्णविधौ अनुस्वारविधौ दीर्घविधौ जशिविधौ चरुविधौ च कर्तव्ये परनिमित्तकः अच आदेशः न स्थानिवत् इत्येवम् अचपरस्मिन् पूर्वविधौ इति सूत्रेण प्राप्तस्य स्थानिवद्भावस्य प्रतिषेधः अनेन उच्यते। येषां सर्वेषां क्रमेण उदाहरणं पश्यामः। तत्र पदान्तविधौ परनिमित्तकः अचः आदेशः स्थानिवत् न इत्यत्र उदाहरणं प्रदर्शयामि। कानि सन्ति इति वाक्यसंस्कारे खिम् जस् अस् लट् इति स्थिते जश्शसोः शिः इति सूत्रेण जसः शि इत्यादेशे किमः कः इति सूत्रेण किमः कादेशे क इ इति जाते नपुंसकस्य झलचः इति सूत्रेण नुमागमे सर्वनामस्थाने च सम्बुद्धो इति उपधादीर्घे कानि इति लभ्यते। तथा अस् लट् इत्यत्र लटः स्थाने झि इत्यादेशे झोन्तः इति अन्तादेशे कर्तरिशप इति शपि अधिप्रभृतिभ्यः शपः इति शपो लुकि अस् अन्ति
असन्ति इति जायते। कानि असन्ति इत्यत्र श्नसोरल्लोपः इति सूत्रेण धातोरकारस्य लोपे कानि सन्ति इति। इदानीं परनिमित्तकः अयम् अकारलोपः धात्वकारलोपः स्थानिवत् स्यात् पूर्वस्य इकारस्य कानि इति इकारस्य इको एणचि इति यणादेशे कर्तव्ये इत्येवं तत्र स्थानिवद्भावेन अच्परगत्वात् यणादेशः प्राप्नोति। स च भवन् यणादेशः पदान्तः सम्पद्यते। यथा कान् यु इत्येवम् अयं यकारः पदान्तः सम्पद्यते इति कृत्वा पदान्तविधौ स्थानिवद्भावः नास्ति इति तत्र अनेन सूत्रेण उक्तत्वात् तत्र यणादेशो न भविष्यति। इदानीं दुर्वचनविधिं प्रति स्थानिवत् न इत्यस्य उदाहरणं सुध्युपास्यः इति। सुधय् उपास्यः इति स्थिते परनिमित्तकः यणादेशः ततः पूर्वस्य धकारस्य दुर्वचनविधिं प्रति स्थानिवत् स्यादिति स्थानिवद्भावेन अच्युत्वात् अनिचि च इति निषेधात् धकारस्य दुर्वचनं न सिद्ध्येत्। दुर्वचनविधौ स्थानिवद्भावनिषेधः यदा अनेन सूत्रेण क्रियते तदा तु यकारादेशस्य स्थानिवद्भाव अभावात् दुर्वचनं सिद्ध्यति। न पदान्तद्दुर्वचन। इदानीं वरे लुप्तं न स्थानिवत्। वरे इत्यस्य उदाहरणम् उच्यते यायावरः इति। या धातोः यङि संयङोः इति द्वित्वे या यश्च यङः इति सूत्रेण यङन्तात् या धातोः वरच् या वर इति। इदानीम् अतोलोप इति सूत्रेण यङः अकारस्य लोपे लोपोव्योर्वलीति यकारलोपे च कृते या वर। अत्र वरे परे कृतस्य अकारलोपस्य स्थानिवद्भावे सति यायु अङ् वर इत्यत्र अजादौ क्ङीति आदोलोप इति च इत्यनेन विहितः आकारलोपः प्राप्नोति। तथा च यायावर इति न सिद्ध्येत्। वरे परे कृतस्य विधेः स्थानिवद्भावनिषेधे तु दोषो नास्ति। इदानीं यलोपस्य उदाहरणं यलोपविधिं प्रति स्थानिवत् नास्ति इत्यस्य उदाहरणं कण्डूतिः इति। कण्डूञ् इत्यस्मात् धातोः कण्ड्वादिभ्यो यक् इति यकि कण्डूय सनाद्यन्ताधातव इति धातुसंज्ञायां ततः क्तिच् क्तौ च संज्ञायामित्यनेन क्तिचि कण्डूय क्तिच् इति स्थिते अतोलोपः इति अल्लोपे कृते परनिमित्तकस्य तस्य यकारलोपे कर्तव्ये स्थानिवद्भावे सति तकारपरगत्वेन लभ्यः लोपोव्योर्वलीति यलोपः न सिद्ध्येत्। यलोपविधौ न स्थानिवत् इति अनेन सूत्रेण उच्यमाने तु यलोपः सिद्ध्यति। इदानीं स्वरविधिं प्रति न स्थानिवत् इत्यस्य उदाहरणं चिकीर्षकः इति। चिकीर्षा अक इत्यवस्थायाम् अतोलोपः इत्यल्लोपे तस्य स्थानिवद्भावेन व्यवधायकत्वे सति ईकारस्य चिकी इति ईकारस्य लिति इति सूत्रेण विहितः उदात्तस्वरः न सिद्ध्येत्। स्वरविधौ न स्थानिवत् इति वचने तु ईकारस्यैव उदात्तस्वरः सिद्ध्यति। इदानीं सवर्णविधिं प्रति स्थानिवत् न इत्यस्य उदाहरणं शिण्ढि इति। शिण्ढि इति शिषुधातोः लोटि मध्यमपुरुष एकवचने सिपि रुधादिभ्यश्नम् इति श्नमि शि श्नम् षु सिप् इति स्थिते शिनष్ सि इत्यत्र सेर्ह्यपिच्च इति सिपः हि आदेशे शिनष్ हि। श्नसोरल्लोपः इति अकारलोपे श्नमः अकारलोपे कृते शिनृष् हि। हुझल्भ्यो हेर्धिः इति धित्वे शिनृष् धि। ष्टुनाष्टुः इति धकारस्य ढकारे शिनृष् ढि। झलाञ्झषि इति षकारस्य जष्ट्वेन डकारे शिनृड् ढि। अत्र अल्लोपस्य स्थानिवद्भावे सति नकारस्य अनुस्वारस्य ययि परसवर्णः इति परसवर्णनकारादेशः न सिद्ध्येत्। सवर्णविधिं प्रति न स्थानिवत् इति स्थानिवद्भावनिषेधेन स दोषः वार्यते। इदानीम् अनुस्वारविधिं प्रति
न स्थानिवत् इत्यस्य उदाहरणं शिंशन्ति इति। पूर्ववत् शिषधातोः रुधादिभ्यः स्नम इति स्नमि लटि प्रथमपुरुषबहुवचने शि स्नम ष झि इति स्थिते झोन्तः इति अन्तादेशे शिनष् अन्ति इति जाते स्नसोरल्लोपः इति सूत्रेण स्नमकारस्य लोपे तस्य स्थानिवद्भावे सति झल्परगत्वाभावात् नश्चापदान्तस्य झलि इति सूत्रेण विहितः अनुस्वारो न सिद्ध्येत्। अनुस्वारविधिं प्रति न स्थानिवत् इति वचनेन सदोषः वारितः। इदानीं दीर्घविधिं प्रति स्थानिवद्भावो नास्ति इत्यस्य उदाहरणं प्रतिदीव्ना इति। प्रतिपूर्वात् दिवधातोः कनिन् प्रत्यये प्रतिदिवन् इति प्रातिपदिकं भवति। ततः तृतीयैकवचने प्रतिदिवन् टा इत्यत्र अल्लोपोनः इत्यकारलोपे कृते प्रतिदिव न आ इति जाते परनिमित्तकस्य अल्लोपस्य स्थानिवद्भावे सति हल्परगत्वाभावात् ऋवोरुपधाया दीर्घ इकः हलिच इति विहितः दीर्घः न सिद्ध्येत्। दीर्घविधौ स्थानिवद्भावनिषेधे तु तत्र हलिच इति सूत्रेण दीर्घे सति प्रतिदीव्ना इति इष्टं सिद्ध्यति। इदानीं दीर्घ जश् विधिं प्रति स्थानिवद्भावो नास्ति इत्यस्य उदाहरणं सग्धिः इति। अदधातोः क्तिनि बहुलञ्छन्दसि इति घस्लादेशे घसति इत्यत्र गमः न झन खन घसां लोपः क्ङित्यनङि इति सूत्रेण उपधालोपे घसति इत्यत्र झलोझलि इति सलोपे घति इति जाते झषस्तथोर्धोधः इति सूत्रेण तकारस्य धकारे घधि अत्र उपधालोपस्य स्थानिवद्भावे सति झलाञ्जश् झषि इति जश्त्वं न सिद्ध्येत्। जश् विधौ स्थानिवद्भावो नास्ति इति उक्तत्वात् अयं दोषो न भवति। ग्धिः इति तत्र जश्त्वविशिष्टं रूपं सिद्ध्यति। अनन्तरं सह शब्देन समासे तस्य सादेशे सग्धिः इति। इदानीं चरुविधिं प्रति स्थानिवद्भावो नास्ति इत्यस्य उदाहरणं जक्षतुः इति। अदधातोः लिटि लिट्यन्यतरस्यामिति सूत्रेण घस्लादेशे लिटः तसि परस्मैपदानल्लतु सुस्थलतु स नल्वमाः इति सूत्रेण अतुसि लिटिधातोरनभ्यासस्य इति द्वित्वे घस् घस् अतुस् इति जाते हलादिशेषः इति सूत्रेण अभ्याससकारलोपे कुहोश्चुः इति चुत्वे अभ्यासे चर्चा इति जष्ट्वे जघस् अतुस् गमः न जन खन घसां लोपः क्ङित्यनङि इत्युपधालोपे कृते जघस् अतुस्। इदानीं इण्कोः इत्यधिकृत्य शासिवसि घसीनाञ्च इति सूत्रेण षत्वे जघृ अतुस्। अत्र उपधालोपस्य स्थानिवद्भावे सति घकारस्य खरिचा इत्यनेन चर्त्वं न सिद्ध्येत् इति दोषः। चरुविधौ स्थानिवद्भावनिषेधेन तु अयं दोषः परिह्रियते। तथा च जकृ अतुस् इति जाते संयोजनेन जक्षतुः इति सिद्ध्यति। इदानीं प्रकृते सुध य उपास्यः इति स्थिते धकारस्य द्विर्वचननिषेधे कर्तव्ये यकारस्य स्थानिवद्भाव अभावात् अच्परगत्व अभावात् द्विर्वचने सुध य उपास्यः इति। अत्र शेखरे विचारः कृतः। अत्र द्विर्वचनसवर्णादिग्रहणं वतिघटित अन्यातिदेशानां त्रिपाद्यामपि प्रवृत्तिबोधनार्थं तेन राम इत्यादौ विसर्गादिसिद्धिः। इत्युक्ते अचोरहाभ्यां द्वे अनचि च इत्यादि द्विर्वचनविधिः त्रिपाद्यां विद्यते। झरोझरि सवर्णे इति सवर्णविधिः मोनुस्वारः नश्चापदान्तस्य झलि इति अनुस्वारविधिः
ऋवोरुपधाया दीर्घ इकः हलिच इति दीर्घविधिः झलाञ्जश्झषि इति जष्ट्वविधिः खरिच इति चर्त्वविधिः च त्रिपाद्यां पठ्यन्ते। तेषाञ्च स्थानिवद्भावसूत्र अपेक्षया असिद्धत्वात् तेषु कर्तव्येषु अचपरस्मिन् इत्यस्य नास्ति प्रवृत्तिः। तथा च तदप्रवृत्त्यर्थं नपदान्तसूत्रे तयोः उपादानं किमर्थम् इति प्रश्नः। तत्र इदं समाधानं भवति। त्रैपादिकस्य असिद्धत्वादेव तत्र अचपरस्मिन् इत्यस्य अप्रवृत्तिः सिद्धा। सिद्धायाः तस्याः कीर्तनमेव ज्ञापयति वतिघटिताः अतिदेशाः त्रिपाद्यां प्रवर्तन्ते इति। तथा च स्थानिवत्सूत्राणामपि त्रिपाद्यां प्रवृत्तौ प्राप्तायाम् अचपरस्मिन् इति सूत्रस्य द्विर्वचनसवर्णानुस्वारदीर्घजश्चर्विधिषु प्रवृत्तिः प्रतिषिध्यते। तेन अन्यातिदेशानां त्रिपाद्यां सर्वत्र प्रवृत्तिरस्ति इति एतस्य च द्विर्वचनाद्यतिरिक्तविधिषु प्रवृत्तिरस्ति इति च ज्ञायते। अचपरस्मिन् पूर्वविधौ इति स्थानिवद्भावः त्रिपाद्याम् एतेषु विधिषु एव नास्ति। स्थानिवदादेश इत्यादीनां त्रिपाद्यां प्रवृत्तौ प्रयोजनं रामः इत्यादौ विसर्गादिसिद्धिः। तथा हि राम सु इति स्थिते ससजुषो रुः इत्यनेन सकारस्य रुः इत्यादेशः। राम रु खरवसानयोर्विसर्जनीयः इति सूत्रेण रेफान्तस्य पदस्य विधीयमाने विसर्गादेशे रामः इति सिद्ध्यति। रामस् इत्यत्र विद्यमानं पदत्वं तदादेशे रामऋ इति रेफान्ते स्थानिवदादेश इत्यतिदेशेन लभ्यते। वतिघटितानाम् अतिदेशानां त्रिपाद्यां प्रवृत्तिरस्ति इति ज्ञापितार्थकथनपरे वाक्ये वतिघटितेति किमर्थम् इति चेत् अन्यथा अन्तरेणापि वतिम् अतिदेशो गम्यते इति भाष्ये वर्तते। यथा अब्रह्मदत्तं ब्रह्मदत्त इत्याह ब्रह्मदत्तवत् इति गम्यते। असिद्धं बहिरङ्गमन्तरङ्ग इत्यादौ वतिं विना अतिदेशः उच्यते। सिद्धस्य असिद्ध इति कथनेन असिद्धवत् इत्येव अर्थः सम्पद्यते। अन्तादिवच्च इष्ठवच्च इत्यादयः वतिघटिताः अतिदेशाः। अन्तादिवच्च इत्यस्य त्रिपाद्यां प्रवृत्तौ क्षीरपेण इत्यादि फलं। तथा हि क्षीरप टा इति स्थिते टाङ्गसिंहसामिनात्स्याः इति सूत्रेण इनादेशे क्षीरप इन आद्गुणः इति गुणे क्षीरप् ए न अत्र अन्तादिवच्च इत्यतिदेशप्रवृत्त्या एकारस्य पूर्वान्तवद्भावेन क्षीरपे इति एकाचुत्तरपदत्वम् आश्रित्य विभक्तिनकारस्य णत्वे क्षीरपेण इति सिद्ध्यति।